तनय सहज ग्राह संघाकुले च संघाकुले प्लस च संसाराख्ये संसाराख्ये महति महति जलधौ मज्जतां नः त्रिधामन् पादाम्बोजे वरद भवतः भक्तिनावं प्रयच्छ तृष्णातो ये मदनपवनोद्धूतमोहोर्मिमाले कृष्णातो ये मदनपवनोद्धूतमोहोर्मिमाले धारावर्ते तनय सहजग्राह संघाकुले च दरवर्ते तनय सहज ग्राह संघाकुले च संसाराख्ये महति जलधौ मज्जतां नस्त्रिधामन् संसाराख्ये महति जलधौ मज्जतां नस्त्रिधामन् पादाम्बोजे वरद भवतो भक्तिनावं प्रयच्छ पादाम्बोजे वरद भवतो भक्तिनावं प्रयच्छ इदानीं पुनः तदेव पूर्वश्लोके यदुक्तं किल तदेव उच्यते अत्रापि अयं संसारः वर्तते अयं संसारः जलधिः इव वर्तते इति वर्तते अतः जलधिमध्ये इदानीं वयं स्मः जलदेः सकाशात् उत्तरणार्थं बहिः आगन्तुं जलधि सकाशात् अन्यत् तीरं प्रति गन्तुम् अस्माकं नावः आवश्यकः नावः काचित् नौः आवश्यकी वर्तते नौः मीन्स् बोट् नौः अस्माकम् आवश्यकी वर्तते अतः नौः नावः हे नौः हे नावः नावं नावः नौभ्यां नौभिः इति भवति गोशब्दवत् भवति गौः गावः अतः इदानीं भवजलदेः सकाशात् उत्तरणार्थम् अस्माकं नौः आवश्यकी वर्तते अतः इदानीं प्रार्थयते हे वरद सर्वेषां वरं ददाति भवान् अतः भवान् वरदः हे वरद पादाम्बोजे भवतः पादाम्बोजे भक्तिनामं प्रयच्छ अतः लौकिक जलदेः सकाशात् उत्तरणार्थं लौकिक नौः आवश्यकी भवति संसाराख्य जलदेः सकाशात् उत्तरणार्थं भक्ति नौः आवश्यकी वर्तते इति वदति भक्ति नौः आवश्यकी वर्तते अतः भक्तिनावं प्रयच्छ अतः अस्माकं भक्तिः पादाम्बोजे तव पादाम्बोजे भक्तिं प्रयच्छ अहम् अत्र अयं वदति अत्र अहं भक्तिं कर्तुम् अपि न समर्थः भवान् एव अस्माकं प्रति तव पादाम्बोजे भवान् एव अस्माकं प्रति भक्तिं प्रयच्छ यदि भवान् एव प्रयच्छति तर्हि अस्माभिः भक्तिं कर्तुं शक्यते अस्माभिरेव भक्तिमपि कर्तुं न शक्यते भक्तिं नाम किं प्रीतिं कर्तुं न शक्यते स्नेहं तव पादाम्बोजे अस्माभिः स्नेहं कर्तुं न शक्यते
कुतः न शक्यते? तव पादां भक्तिः नाम स्नेहः। तव पादाम्बोजे अस्माकं स्नेहं कर्तुमपि न शक्यते। कुतः न शक्यते? अस्माकं स्नेहः संसारे वर्तते। यदि संसारे अस्माकं स्नेहः न भवति तर्हि तव पादाम्बोजे कथं स्नेहं कर्तुं वयं शक्नुमः? अतः संसारे यः अस्माकं स्नेहो वर्तते तं स्नेहम् अपसार्य तव पादाम्बोजे अस्माकं स्नेहं प्रयच्छ। स्नेहः एव भक्तिः, भक्तिः एव नौः। तादृशभक्तिनामं प्रयच्छ। तेन किं भवति? संसाराख्यं जलधिं वयं तर्तुं समर्थाः भवेम इति वदति। तत्र जलधौ किं वर्तते? कुतः एतस्मात् संसारात् बहिः कुतः आगन्तव्यं? तरणं कुतः? Why should we go across from this samsara? Why should we go out of this samsara? अतः वदति अयं संसाराख्य जलधिः। जलधि मध्ये किं वर्तते? दारा वर्ते। दारा नाम पत्नीः। पत्नीः आवर्तः इव वर्तते। आवर्तः अस्य किम् उच्यते इंग्लिश मध्ये? सुळि। Whirlpool. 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 अस्मिन् संसारे अस्माकं दाराः सन्ति किल? दारा वर्ते। दाराः सन्ति। दाराः एव आवर्तः। वर्लपूल। वर्लपूल मध्ये आवर्तसदृशं दाराः आवर्तः इव वर्तन्ते। दाराः इति संस्कृतभाषायां नित्यपुल्लिङ्गशब्दः। दाराः इति नित्यपुल्लिङ्गशब्दः। अर्थः पुनः कलत्रं पत्नी इत्यर्थः, परन्तु नित्यपुल्लिङ्गशब्दः दारा शब्दः बहुवचनान्ते वर्तते। दाराः इति। दाराः एव आवर्तः। नित्यबहुवचनं। नित्यबहुवचनं। अतः दाराः एव आवर्तः। दारः इति नास्ति, दाराः एव। अर्थः कः? दाराः पत्नीः पत्नी इत्येव अर्थः। दाराः एव आवर्तः नाम वर्लपूल भवति। तस्मिन् आवर्ते वयम् इदानीं स्मः। सः आवर्तः कुत्र वर्तते? संसारे वर्तते। अतः संसाराख्यः जलधिः समुद्रः। तस्मिन् समुद्रे आवर्तः वर्तते। कः सः आवर्तः? दाराः एव आवर्तः। पत्नी एव आवर्तः। पत्नी मध्ये यदि भवान् पतति तर्हि सा वर्लपूल इव अधः आधारयति, आकर्षयति। दारावर्ते। अनन्तरं किं वर्तते जलधि मध्ये? तनय सहजग्राह संघाकुले च। तनयः वर्तते। तनयः तनयः नाम पुत्रः। अनन्तरं सहजः। अस्माकं सहजाः भ्रातरः भगिन्यः इत्यादयः सहजाः वर्तन्ते। एवञ्च तनयः अथवा तनयाश्च सहजाश्च तनयाश्च सहजाश्च तनयसहजाः। तनयसहजाः एव ग्राहसङ्घाकुलः। ग्राहः नाम किं? टॉर्टोइस। शार्क। अन्यद् वर्तते किल? मकरः। मकरः गजेन्द्रं स्वीकृतवान् किल? क्रोकोडैल। नक्र।
Crocodile. क्रोकोडैल् Graha. नक्रवदनं नक्रः नक्रः इति Nakra. उच्यते। एवं तनयाः एवं सहजाः एव नक्राः इव अस्मिन् जलदौ वर्तन्ते। सहजाः कति वर्तन्ते? बहवः वर्तन्ते। अतः तनयः अन्यः सहजाः बहवः वर्तन्ते। अर्थात् बान्धवाः बहु जनाः वर्तन्ते, सम्बन्धिनः। ते सर्वे नक्राः इव अस्मिन् संसारे अस्मान् खादितुम् आगच्छन्ति। अतः तनयसहजग्राह सङ्घाकुले ग्राहसङ्घः एव वर्तते, समूहः एव वर्तते। तादृशसमूहेन आकुलितः अयं जलधिः विशिष्टः विशिष्टः आकुलितः संयुक्तः तादृशग्रहाः इतः ततः अस्मिन् संसाराख्ये जलधौ एकत्रितः तत्र सञ्चरन्ति। अतः अस्मान् ते खादन्ति। अतः तनयसहजग्राहसङ्घाकुले जलधौ धारावर्ते जलधौ। अनन्तरं किं वर्तते? मदनपवनोद्धूत मोहोर्मिमाले। मदनः एव पवनः। मदनः एव पवनः। मदनः नाम मन्मथः। मन्मथः अस्माकं मनसि वर्तते। अतः मन्मथः एव पवनः वायुः। तेन मोहः एव ऊर्मिः। ऊर्मिः नाम तरङ्गः। समुद्रमध्ये एकः तरङ्गः न भवति, पुनः पुनः आगच्छन्तः एव भवन्ति तरङ्गाः बहवः। कुतः? अस्माकम् इदानीम् आहारे मोहः, विहारे मोहः, सर्वत्रापि मोहाः प्रतिक्षणम् अस्माकं मनसि मोहाः समुत्पन्नाः भवन्ति। अतः ऊर्मयः वर्तन्ते जलधिमध्ये ऊर्मयः वर्तन्ते। ऊर्मिः ऊर्मयः। ऊर्मिः तरङ्गः। बहवः तरङ्गाः आगमिष्यन्ति संसारे। नाट् ओन्ली one wave. There are many waves in this ocean. Samsara ke jalado. The samsara, it is an ocean. In this ocean there are so many waves. How many waves? Countless. मोहः एव ऊर्मिः। मोहाः एव ऊर्मयः। सोऽपि ऊर्मयः किमभूत्? इदानीम् अस्माकं मनसि यः कामः वर्तते, कामः नाम सामान्यरूपेण इच्छा। बह्व्यः इच्छाः समुद्भवन्ति। तादृश इच्छा एव कामः एव पवनः। तेन उद्धूतः, सम्यक् ताडितः पवनेन, तेन किं भवन्ति? ऊर्मयः एवं भवन्ति। यदा वेगेन सरोवरमध्ये पवनस्य आघातः भवति तर्हि सरोवरमध्ये ऊर्मयः बहुवेगेन अति उन्नतस्थानं पुनः नीचस्थानम् उन्नतनीचस्थानं प्राप्य संक्षोभं कुर्वन्ति। तद्वदेव अस्माकं जीवनेपि तथा कामः, विविधप्रकाराः कामाः एव पवनाः। तादृशपवनैः उद्धूताः मोहोर्मयः प्रकर्षेण उद्धूताः, उत्कृष्टरूपेण धूताः, ताडिताः मोहोर्मयः। मोहाः एव ऊर्मयः। तादृश ऊर्मिभिः
आकुलितः अयं संसारः। अत्र एवं चेत् संसार जलदौ बहवः तरङ्गाः सन्ति। तरङ्गाः संसारजलदौ कीदृश सामान्यजलदौ तरङ्गाः भवन्ति। तेऽपि तरङ्गाः पवनेन ताडिताः सन्तः नीचोच्चभावं गताः आगमिष्यन्ति। तद्वदेव अत्रापि संसाराख्यजलदौ मोहाख्य तरङ्गाः नीचोच्चभावं गताः सन्तः बहवः अत्र उपलभ्यन्ते। परन्तु नीचोच्चभावं कुतः उच्चोच्चभावं कुतः ते प्राप्नुवन्ति? पवनोद्धूताः। पवनः कः? अत्र संसारजलदौ पवनः कः? कामः। मदनः एव पवनः। तादृशपवनेन उद्धूताः। किन्तु मालाः ऊर्मिमाला ऊर्मयः ऊर्मीनां मालाकारेण बहु इति अर्थः। माला इत्यस्य अस्माकं माला वर्तते। तद्वदेव ऊर्मिमालाकुलेऽस्मिन् मालः भवति। ऊर्मिमाले कुत्र? जलधौ इत्यत्र। अनन्तरं पुनः तृष्णातोये। पुनः अत्र संसाराख्य जलदि मध्ये जलं किं? तृष्णा स्त्रीलिङ्गः। तृष्णा एव जलं। तृष्णा एव तोयं। तृष्णातोये। तृष्णा एव तोयः तोयं तस्मिन् तृष्णातोये। ओके। तृष्णातोये मदनपवनोद्धूत मोहोर्मिमाले धारावर्ते तनय सहजग्राह संघाकुले संसाराख्ये महति जलदौ। अतः अयं जलदिः न सामान्यः महान् वर्तते। सप्तमी मध्ये महति महान् महान्तो महान्तः। हे महान् हे महान्तो महान्तः। महान्तं महान्तो महतः महता महद्भ्यां महद्भिः महते महद्भ्यां महद्भ्यः महतः महद्भ्यां महद्भ्यः महतः महतो महतां महति महतो महत्सु महति। सप्तमी महति जलदो मज्जतां निर्मग्नं। मज्जतां नाम नैव हन्तः निमग्नानां मज्जनोन्मज्जनानां पुनः पुनः तत्र मग्नानाम् अन्तर्गतानाम् अस्माकं नौः अत्यन्तम् आवश्यकम्। अतः नः मज्जतां नः हे भो त्रिधामन् इति वो त्रिधामन् इति संबोधन। त्रीणि धामानि यस्य सः त्रिधामा। त्रिधामा त्रिधामानो त्रिधामानः तत्सम्बद्धो हे त्रिधामन् इति रूपम्। ज्ञातं वा? त्रीणि धामानि शेतुद्वीपः अनन्तासनं वैकुण्ठः इति त्रीणि धामानि सन्ति। कस्य? विष्णोः। अतः त्रीणि धामानि यस्य धामानि त्रीणि सन्ति सः त्रिधामा। तत्सम्बुद्धौ हे त्रिधामन्। ज्ञातं वा? हे त्रिधामन् हे वरद। अत्र इदं स्वारस्यं किम्? अत्र अयं कविः वर्तते। भवतु तव प्रार्थनां स्वीकृत्य अहं भक्तिरसाख्यं नावम् अहं प्रेषयामि। भवान् नावं स्वीकृत्य किं करोति? संसारात् बहिरागत्य तिष्ठति। भवान् एक एव न, कोटिसङ्ख्याकाः जीवाः भक्ताः एवं सन्ति। ते सर्वे अस्मिन्
संसाराख्य जलधिम उत्तार्य यदि बहिः आगमिष्यन्ति ते कुत्र निवसन्ति तेषां किं स्थलम् इति चेत् अतः उच्यते वो त्रिधामन् तव समीपे धामत्रयं वर्तते तत्र अस्माकं स्थलं भवति अतः भक्तिनामं स्वीकृत्य यः संसारसमुद्रम् उत्तार्य बहिरागच्छति तस्य कुत्र वासः भवेत् अतः उक्तं त्रिधामन् तव समीपे स्थलं नास्ति इति न तव समीपे धामत्रयं वर्तते भोः एकैकमपि धाम यद्वर्तते किल तत् अत्यन्तं बृहत् वर्तते अतः तत्र स्थलावकाशः नास्ति इति न भवान् वदति रष्या देशं प्रति आगच्छतु मया पृच्छ्यते तत्र आगत्य मया कुत्र स्थातव्यं किं मम स्थलं वर्तते वा इति भवान् वदति रष्या भारतदेशादपि अत्यधिको वर्तते एवं स्थलं वर्तते चेत् तत्र गन्तुं शक्यते यदि स्थलमेव न भवति चेत् किं करणीयम् अतः अयं भक्तः वदति भक्तिनामं स्वीकृत्य अहं संसारजलधिम् उत्तार्य संसारजलधिम् अतिक्रम्य यदि बहिः आगच्छामि मम वासार्थं किं स्थानम् उपलभ्यते वा उपलभ्यते त्रिधामन् इति अतः एव तत्र पदं निक्षिप्तम् अन्यत्र कुत्र गन्तव्यं भोः इतः निष्कासितः अन्यत्र तस्य पुनः प्रक्षेपणम् आवश्यकं किल यदि अन्यत्र जलं स्थलमेव न भवति कुत्र अतः त्रिधामन् इति उक्तवान् अतः तव समीपे स्थलं नास्ति इति न भवान् त्रिधामः वर्तते अतः भो त्रिधामन् इति उक्तम् तृष्णातो ये मदनभवनोद्धूतमोहोर्निमाले धारावर्ते तनयसहजग्रासङ्घाकुले च संसाराख्ये महति जलधौ मज्जतां न त्रिधामन् पादाम्बोजे वरद भवतो भक्तिनामं प्रयच्छ कृष्णतो ये मदनपवनोद्धूतमोहोर्मिमाले धारावर्ते तनयसहजग्राः सङ्घाकुले च संसाराख्ये महति जलधौ मज्जतं न स्त्रिधामन् पादम्बोजे वरद भवतो भक्तिनामं प्रयच्छ तृष्णतो मदनपवनोद्धूत मोहोर्मिमाले धारावर्ते तनयसहजग्राः सङ्घाकुले च संसाराख्ये महति जलधौ मज्जतं न स्त्रिधामन् संसाराख्ये महति जलधौ मज्जतं न स्त्रिधामन् पादाम्बुजे वरद भवतो भक्तिनामं प्रयच्छ कृष्णतो ये मदनपवनोद्धूतमोहोर्मिमाले धारावर्ते तृष्णा एव तोयं तृष्णातोयं तस्मिन् तृष्णातोये मदनपवनोद्धूतमोहर्मिमाले मदनः एव पवनः तेन पवनेन उद्धूताः मोहाः एव ऊर्मयः मोहाश्चते मोहाः एव ऊर्मयः मोहोर्मयः पवनेन उद्धूताः पवनोद्धूताः मोहोर्मीनां माला मोहोर्मिमाला मदनपवनेन उद्धूता माला तस्मिन् माला यस्मिन् मदनपवनोद्धूतमाला यस्मिन् सः मदनपवनोद्धूत मोहोर्मिमालः तस्मिन् माले जलधौ यद्यपि माला शब्दः स्त्रीलिङ्गे वर्तते बहुव्रीहि समासमध्ये मालः इति भवति तदा अतः किं करणीयं
अतः मालापर्यन्तम् एकं पदं स्वीकृत्य पुनः अन्यत् पदं स्वीकृत्य तयोः पदयोः मध्ये बहुव्रीहिसमासः करणीयः। इदानीं मया क्रियते, पश्यतु अत्र मोहाः एव ऊर्मयः मोहोर्मयः। मोहोर्मीनां माला मोहोर्मिमाला, यतः माला शब्दः स्त्रीलिङ्गे वर्तते, अतः मोहोर्मीनां माला। इदानीं तव कण्ठे मणयः वर्तन्ते, मणयः कृष्णमणयः इति भवतु, तुलसीमणयः। कृष्णमणीनां माला कृष्णमणिमाला माला। अनन्तरम् अत्रापि मोहोर्मयः मोहोर्मीनां माला मोहोर्मिमाला इति अभूत्। अस्माकं किम् आवश्यकं, माले इति भवेत्, जलधौ इत्यस्य विशेषणं। जलधि शब्दः पुल्लिङ्गे वर्तते। जलं ध्रियते इति जलधिः, अतः जलधि शब्दः पुल्लिङ्गे वर्तते, अतः माला इति अभूत्, माले इति भवेत्। कथं भवति, अतः पवनेन उद्धूताः पवनोद्धूताः। मदनः एव पवनः, मदनपवनः, मदनपवनेन उद्धूता मदनपवनोद्धूता। कुतः, माला उद्धूता का माला, उद्धूता का माला। केषां माला, ऊर्मीनां माला। ऊर्मिणां केते ऊर्मयः, नैव, ऊर्मयः केते मोहाः, मोहाः एव ऊर्मयः, अतः मोहाः एव ऊर्मयः मोहोर्मयः। मोहोर्मीनां माला मोहोर्मिमाला। मोहोर्मिमाला इति स्वीकृत्य अत्र अतः पवनेन, मदनः एव पवनः, पवनेन उद्धूता पवनोद्धूता, पवनोद्धूता मोहोर्मिमाला। यस्मिन् कुत्र वर्तते इदानीम् इयं माला, जलदौ, अतः यस्मिन् सः पवनोद्धूत मदनपवनोद्धूत मोहोर्मिमालः, तस्मिन् मदनपवनोद्धूत मोहोर्मिमाले जलधौ। ज्ञातं वा? इदानीम् अत्र करोतु। इदानीम् अत्र भवान् मालां स्वीकृतवान् किल, तुलसीमाला, तुलसीमाला युक्तः कः, देहः, कण्ठः। अतः कण्ठस्य विशेषणं करणीयं चेत् तत्र किं, कान्तिमाला, मालः, कान्तिमाला, कान्तियुक्तमाला, तुलसीमाला, तुलस्या कृता माला तुलसीमाला। सुंदर तुलसीमालः, किं सुंदर तुलसीमाला, कः, बहुव्रीहिसमासः, नैव, कः, देहः, सुंदर तुलसीमाले अस्मिन् देहे अस्मिन् कंठे। सुंदर तुलसी माले अस्मिन् कंठे। कंठः पुल्लिङ्गः, अतः कंठे किं वर्तते, कीदृशः कंठः, सुंदर तुलसीमाले कंठौ, कंठे माले कंठे स्वरः बहिरागच्छति इति उक्तवान्। अत्यन्तं भवतां मधुरस्वरः, मधुरस्वरः कंठात् बहिरागच्छति। कीदृशकण्ठः, सुंदर तुलसीमाले कंठे अयं स्वरः समुत्पन्नः। सुंदर तुलसीमाले कंठे, कंठः, कंठः पुल्लिङ्गः। तदानीं कथं, तुलस्याः माला तुलसीमाला, सुंदरी तुलसीमाला
यस्मिन् कुत्र वर्तते सुन्दरी तुलसीमाला कण्ठे वर्तते अतः सुन्दरी तुलसीमाला यस्मिन् सः कण्ठः सुन्दर तुलसीमाला कण्ठः तस्मिन् सुन्दर तुलसीमाला कण्ठे कण्ठे स्वरः सुमधुरः वर्तते तत् सर्वत्रापि बहुव्रीहि समासः अत एव क्रियते तद्वान् इति यस्य येषां बहुव्रीहिः इति यस्य ययोः येषाम् इति यदि प्रयोगः भवति तर्हि बहुव्रीहि समासः यस्य सः येन सह यं सः येषां ते इदानीं पश्यतु अयं वर्तते अयं तपोधनः कः अयं तपोधनः यद्यपि भोः धनम् इति नपुंसकलिङ्गे वर्तते अयं कीदृशः तपोधनः कथं तपः एव धनं यस्य सः तपोधनः यस्य अर्जुनसखा वर्तते किल तस्य धनं किं समीपे तपः एव धनम् अतः सः तपोधनः भवति भवान् अस्ति वा तपोधनो वा आम् इति वदति आं वदतु आम् तपोधनः किं नाम तपोधन what is the meaning of tapodana yes you are having money what type of money tapas that type of money that only you are having not this laukik money that's why we called you as tapodana are you maybe अतः मोह ज्ञातं वा पवनमदनोद्धूत मोहोर्विमाले अस्मिन् संसार जलदौ महति जलदौ अनन्तरं किं वर्तते दारावर्ते दाराः एव आवर्तः दारावर्तः रूपकालङ्कारः दाराः एव आवर्तः दारावर्तः तस्मिन् दारावर्ते महति जलदौ अनन्तरं किं वर्तते दारावर्ते तनय सहजग्राह संघाकुले च इति वर्तते तनय सहजग्राह तनयश्च तनयः एकः भवति वा बहवः भवन्ति वा तनयाश्च सहजाश्च तनय सहजाः रामश्च लक्ष्मणश्च किं रामलक्ष्मणौ द्वन्द्वसमासः रामश्च लक्ष्मणश्च द्वन्द्वसमासः रामाश्च लक्ष्मणाश्च रामलक्ष्मणाः बहुवचनं तद्वदेव तनयाश्च सहजाश्च तनयसहजाः द्वन्द्वसमासः तनयसहजाः एव ग्राहाः तनयसहजग्राहाः नक्राः अत एव ते वक्राः रूपकालङ्कारपि सर्वत्र रूपकालङ्कार एव भवेत् तनयसहजाः एव यतः वक्राः अत एव अत्र उक्तं नक्राः इति तनयाः सहजाः अस्माकं विषये सर्वदा वक्राः भवन्ति सहायं न कुर्वन्ति अतः ते नक्राः इति उक्तम् अतः तनयसहजग्राहाः तनयसहजग्राहाणां न केवलम् एकः तनयसहजानां ग्राहाणां सङ्घः वर्तते अस्मिन् संसारे सङ्घः कथं भवति इति चेत् एकदैव अस्माकम् अत्र उत्पत्तिः इति न संसारे बहुवारम् अस्माकम् उत्पत्तिः एकस्मिन् जन्मनि एकः तनयः दशतनयाः वा सहजाः बहवः एकस्मिन् जन्मनि भवन्ति पुनः अन्यस्मिन् जन्मनि पुनः अन्ये भवन्ति पुनः अन्यस्मिन् जन्मनि पुनः अन्ये भवन्ति इति आहत्य अस्माकम् अस्य जीवस्य कृते कति तनयाः आसन्
कति सहजाः कति आसन् कोटिसङ्ख्याकाः सन्ति अतः Попроси Ангавину принести мне попить. Я убираю. Пить хочу. सहजतनय ग्राह सङ्घः सङ्घेन आकुलः सङ्घाकुलः तस्मिन् सङ्घाकुले आकुलः नाम युक्तः युक्तः तनय सहजग्राह सङ्घाकुले च गङ्गाकुले दारावर्ते तनय सहजग्राह सङ्घाकुले च संसाराब्दौ महति जलदौ संसाराख्ये महति जलदौ संसाराख्ये संसाराख्यः जलदिः संसाराख्ये सप्तमीविभक्ति एकवचने महति सप्तमीविभक्ति एकवचने महान् शब्दः महति जलदौ जलदिः जलदी जलदयः सप्तमीविभक्ति एकवचने हरिशब्दवत् महति जलदौ मज्जतां मज्जतां मज्जन् मज्जन्तौ मज्जन्तः मज्जतीति मज्जन् मज्जन् मज्जन्तौ मज्जन्तः मज्जतां षष्ठी विभक्ति बहुवचने मज्जतां नः अस्माकं नः इति षष्ठी विभक्ति बहुवचने वर्तते मज्जतां नः Попросил, да? Он не отвечает. Наверное, наблюдание тренируется. Позвони ему, скажи. Я звоню, не отвечает. संसाराख्ये महति जलदौ मज्जतां नः अनन्तरं किं वर्तते संसार वद अर्जुनसखा संसाराख्ये महति जलदौ महति जलदौ मज्जतां नः त्रिधामन् मज्जतां नः त्रिधामन् तदुक्तं त्रिधामन् इति पादाम्बोजे पादाम्बोजे पादौ एव पादाम्बोजः अम्बोजः अम्बोजौ अम्बोजाः तो अम्बोजे पादौ एव अम्बोजे पादाम्बोजे पादौ अम्बोजे इव पादौ पादाम्बोजः तस्मिन् पादाम्बोजे पादौ एव अम्बोजः अम्बोजं मध्ये भवति अम्भसि जायते इति अम्बोजम् अम्बोजम् अम्बोजे अम्बोजानि अम्बोजः अम्बोजम् पादौ एव अम्बोजे पादाम्बोजे पादौ अम्बोजे इव पादौ यस्य सः पादाम्बोजः तस्मिन् पादाम्बोजे भक्ति नौकम भक्ति नामम हे वरदा इति भवतः पादाम्बोजे У меня в воде в термосе там стакан, термос горячий, стакан там вода. Clear. प्रयच्छतु यच्छतु यच्छतात् यच्छतां यच्छन्तु Лот दान दाने इति धातुः लकार. लोट्लकार मध्यमपुरुषे एकवचने प्रयच्छ इति रूपम् एकवचने प्रयच्छतु प्रयच्छ भक्तिः एव नौः भक्तिनौः तं भक्तिनावम् इति तां भक्तिनावं नौः नावौ नावः द्वितीयव्यक्ति एकवचनं तृष्णातो ये मदनभवनोद्धूतमोहर्मिमाले दारावर्ते तनयजनजग्राह सङ्घाकुले च संसाराख्ये महति जलदौ मज्जतां नस्त्रिधामन् पादाम्बोजे वरद भवतो भक्तिनावं प्रयच्छ अत्र किं कुर्वन्ति ते तव पादाम्बोजे अस्माकं भक्तिनावं प्रयच्छ इति प्रार्थना कृता पादः एव अम्बोजः इव पादः पादाम्बोजः तस्मिन् इति एकवचनमपि कर्तुं शक्यते अत्र
प्रयच्छ किं कां प्रयच्छ किन्तु पदम्बोजे सप्तमी विभक्ति अत्र भवतः पादाम्बोजे भक्तिः नामं प्रयच्छ कुत्र भक्तिः भवेत् अस्माकं पदम्बोजे सप्तमी विभक्ति अतः भक्तिना अतः प्रयच्छ कां प्रयच्छ भक्तिनामं प्रयच्छ कुत्र भक्तिनामं प्रयच्छ पादाम्बोजे कस्य पादाम्बोजे भवतः पादाम्बोजे किमुद्दिश्य क्रियते हे वरदा वरं ददाति इति वरदः तत्सम्बुद्धौ हे वरद पादाम्बोजे वरद भवतो भक्तिनामं प्रयच्छ अनन्तरं पुनः कीदृशः सः त्रिदामन् इति विशेषणं दत्तं केषां भक्तिनामं प्रयच्छ माजतं नः कीदृशां नः मज्जतां नः कुत्र मज्जतां नः जलदौ कीदृशे जलदौ महति जलदौ पुनः कीदृशे संसारः पुनः कीदृशे संगाकुले पुनः कीदृशे धारावर्ते पुनः कीदृशे ऊर्मिमाले पुनः कीदृशे तृष्णातोयि मदनभवनोद्धूतमोहोर्विमाले धारावर्ते तनयसारग्राहसङ्घाकुले च संसाराख्ये महतिजलधौ मज्जतां नस्त्रिधामन् पादाम्बोजे वरद भवतो भक्तिनामं प्रयच्छ कृष्णातो ये मदनपवनोद्धूतमहोर्मिमाले छन्दस् तदेव न मालिनी नहीं तृष्णातो ये इति वर्तते मालिनी मध्ये ननमये युतेयं न नगणः आवश्यकः एतत् पुनः सर्वदा तृष्णातो ये आरम्भे तृष्णातो मकारः आगतः सूर्याश्वैर्मसजस्ततः सुगुरवः शार्दूलविक्रीडितम् कृष्णातो ये मदनपवनोद्धूत मोहोर्मिमाले 19 अक्षराणि भवन्ति पश्यतु तथा कृष्ण भौनतो तद्गुरु चेत् तृष्णातो 17 मन्दाक्रान्त कच्चित् कान्त विरहगुणा स्वाधिकारात् प्रमत्तः मन्दाक्रान्त जलधिशलगैर्भौनतो तद्गुरु चेत् मन्दाक्रान्त जलधि षट् अगैः जलधि मध्ये एकदा यति षट् मीन्स् षट् संख्या 6 4 + 6 10 अगा मीन्स् सप्त कुलपर्वतानि पूर्वतः अतः सप्तमध्ये अतः यदि पठितुं शक्यते तर्हि चतुरक्षरानन्तरम् एकदा स्टाप् करोतु अनन्तरं 6 अनन्तरं 7 अतः उच्यते इदं नतवरवपुः कर्णयोः कर्णिकारं बिभ्रत्वसा कनककपिशं वैजयन्तीं च मालाम् अत्रापि दारावर्ते 4 अक्षराणि दारावर्ते महतिजलधौ इदानीं दारावर्ते इति तत्रैव प्रारम्भः तृष्णातो ये मदनभवनो не понял ни в коем случае ты что серебряная вода मदनपवनः मदनपवनोद्धूतदूर्मो विमाले नैव पातुं शक्यते ततः अत्र श्लोके तथैव उक्तं तृष्णातो ये तृष्णातो ये
महती तृष्णे महती no तृष्णायम महती तृष्णायम महति तृष्णायाम् इति न भवति महत्यं तृष्णायम संस्कृतं तथैव महत्यं तृष्णायम सुलभरूपेण न गच्छति महति जलदौ महत्यं तृष्णायम महति कृष्णमयं महत् तृष्णमयं किम् इति वक्तव्यम् समीचीनं वा समीचीनं तृष्णातो ये मदनपवनोद्धूतदूर्मोऽविमाले तृष्णातोऽयं तोयः तृष्णाख्य तोयम् इत्येव भवति अत्र बहुरी समासः न क्रियते अतः तोयं तोये तोयानि चिन्ता नास्ति तृष्णा एव तोयं तृष्णातोयं तस्मिन् तृष्णातोये तृष्णातोयं तृष्णातोये तृष्णातोयानि इत्येव विग्रहवाक्यं भवति तद्विशेषणं भवति मदनपवनोद्धूत मोहर्विमाले तत्र पुनः मालः मालो मालाः इति भवति यतः स तु साक्षात् तस्य विशेषणं भवति कस्य विशेषणं भवति जलधौ महति जलधौ अतः स्पष्टं सम्यक् स्पष्टम् एवं सम्यक् यदि स्पष्टं भवति तर्हि तत्र विहर्तुं शक्यते विहारं कर्तुं शक्यते पूर्णरूपेण स्पष्टता भवेत् कृष्ण